हरिः ओं सुप्रभातं नमांसि। स्वस्ति सर्वेभ्यः। 26-द्विसहस्रतमे अब्दे मार्च् मासस्य 10 दिनाङ्कः। कलियुगाब्दः 27-1अधिक-500। श्रीविश्वावसुनाम संवत्सरः उत्तरायणं। शिशिरऋतुः। फाल्गुनः मासः। सौरमानरीत्या कुम्भमासस्य 26 दिनं कृष्णपक्षः। तिथिः सप्तमी। वासरः भौमवासरः। नक्षत्रम् अनुराधा। योगः हर्षणः। करणं विष्टिः। तदुपरि भवः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः दीनानुकम्पायुक्ताः दानशीलाः धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।